देव्या स्तोत्रं नाम सहस्रकम् पुण्यात्मन् पुण्यलाभाय तितीर्षु भवसागरम् सर्वदा शान्ति लाभार्थं पठन्तु मुक्तिदायकम् सहस्रनाम संयुक्तं विरजास्तोत्रमुत्तमम् प्रवक्ष्यामि यथा ज्ञानं यथा शक्ति प्रयत्नतः माहात्म्यमनुसृत्यापि भक्तिविश्वासचिन्तनै दिव्यरूपं महादेव्या हृदि निधाय भावतः भाववेगतया चापि चिन्तयित्वा सभक्तिकां नाम गुणविशेषैश्च नामामृतं निगद्यते तच्चोपस्थाप्यते नत्या सत्यं तं हि प्रयासतः जगन्मङ्गलसिद्ध्यर्थं महामाया प्रसादतः शृणोतु सादरं नित्यं तत्र हस्यामलौकिकां नाभिपीठे गदाक्षेत्रे श्रीमद्वैतरणीतटे विरजा सा महादेवी जाजीपुरे विराजते निरुपमा निराधारा नाभिपद्मा विलासिनी महागुणा महाशक्ति सर्वपापापहारिणी सर्वकामप्रदा चैव सर्वशक्ति समन्विता महाशक्ति प्रदात्री च महाभित्ति विनाशिनी माहेश्वरी महाभीमा महाविपत्तिहारिणी धर्मार्थकामदघोरा विश्वकल्याणकारिणी महाशक्त्या महादेव्या जस्यः वीरजसः किल सहस्रनाम पाठेन श्रवणेनावधानतः विरजाशीर्विलिप्सुभिः भक्तवृन्दैर्विशेषतः प्रसादः लभ्यते नूनं।